प्रातः स्मरामि रमया सह वेङ्कटेशं मन्दस्मितं मुखसरोरुहकान्तिरम्यं माणिक्यकान्तिविलसन्मुकुटोर्ध्वपुण्ड्रं पद्माक्षलक्षमणिकुण्डलमण्डिताङ्गम्। प्रातर्भजामि कररम्यसुषङ्गचक्रं भक्ताभयप्रतगटिस्थलदत्तपाणिं श्रीवत्सगौस्तुभलसन्मणिकाञ्चनाढ्यं पीताम्बरं मदनकोटिसुमोहनाङ्गम्। प्रातर्नमामि परमात्मपदारविन्दम् आनन्दसान्त्रनिलयं मणिनूपुराढ्यम् एतत्समस्तजगतामपि दर्शयन्तं वैकुण्ठमद्रभजतां करपल्लवेन। व्यासराजयति प्रोक्तं श्लोकत्रयमितं शुभं प्रातःकाले पठेत्यस्तु पापेभ्यो मुच्यते नरः।